श्री गणपति अथर्वशीर्ष। ओम भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाशभिर्जत्राः, स्थिरंगे तुष्टुवासन्तनुभिः, वयसेम देवहितं यदायुः। ओम स्वस्ति न इंद्रो वृद्धस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति न ताक्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ओम तन्मामवतु तद्वक्तारवतु, अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम नमस्ते गणपते, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मसि नित्यं। ऋतं वच्मि सत्यं वच्मि, औ त्वं माम् औ वक्तारम् औ श्रोतारम् औ दातारम् अवधातारम् अवानुचानमौ शिष्यम् औ पश्चातात् औ पुरस्तात् अवोत्तरातात् औ दक्षिणातात् औ चोर्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वम् आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दादितयोषि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोषि। सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं तत्प्रतिष्ठति, सर्वं जगदिदं तत्प्रतिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्यपदानि, त्वं गुणत्रयातीतः, त्वं वस्तात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोऽहम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदन्तरम्, अनुस्वारः परतरः अर्धेन्दुलसितं, तारेण ऋद्धम् एतत्त्वमनुस्वरूपम्। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वार चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानम्, सहिता सन्धिः, सहसा गणेश विद्या गणकृषिः, निश्चय गायत्री छन्दः, गणपतिर्देवता। ओम गंगणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि, तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पापं कुशमधारिणं, रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम्, रक्तं लम्बोदरं शूर्पकर्णकं, रक्तवाससं रक्तगन्धानुलिप्ताङ्गं, रक्तपुष्पैः सुपूजितं, भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्, आविर्भूतं च सृष्टियादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये, नमस्तेस्तु लम्बोदराय एकदन्ताय, विघ्ननाशिने शिवसुताय, श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षं योधिते, स ब्रह्म भूयाय कल्पते, स सर्वतः सुखमेध्यते, स सर्वविघ्नैर्बाध्यते, स पञ्चमहापापात् प्रमुच्यते। सायं ध्यानो दिवसे कृतं पापं नाश्यति, प्रातर्ध्यानो रात्रे कृतं पापं नाश्यति, सायं प्रातः प्रायुजानो अपापो भवति, सर्वत्राधियानो पापविघ्नो भवति, धर्मार्थकाममोक्षं च विन्द्यति। इदम् अथर्वशीर्षं शिष्याय न देयं, यो यदि मोहाद्यास्यति स पापी यान भवति। सहस्रावर्तनात् यं यम कामधीते, तं तमेन साध्येत्। अनेन गणपतिं भीषिं चयति, स वाग्मी भवति। चतुर्थयामन् प्रसन्न जपति, स विद्यावान् भवति, स यशोवान् भवति। इत्यर्थवर्णवाक्यं ब्रह्माध्यावरणं विद्यात्, न बिभेति कदाचनेति। यो दुर्वाकुर्जयति स वैष्णवोपमो भवति, यो लाजर्यति स यशोवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति, यः साजिस्मृतिर्जयति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्राहयित्वा
सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रति माशं निधो वाजपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्वति य एवं वेद इत्युपनिषत्। ओम सहनावतु सहनो भुनक्तु सवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाशिभिर्यत्राः स्थिरङ्गैस्तुष्टुवासन्तनुभिः वयसेम देवहितं यदायुः। ओम स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाशभिर्यत्राः स्थिरङ्गैस्तुष्टुवासन्तनुभिः वयसेम देवहितं यदायुः। ओम स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम तन्मामवतु तद्वक्तारवतु अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं माम् औ वक्तारम् औ श्रोतारम् औ दातारम् औ धातारम् अवानुचानमौ शिष्यम् औ पश्चातात् औ पुरस्तात् औ उत्तरातात् औ दक्षिणातात् औ चोर्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्प्रतिष्ठति सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणत्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोऽहम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्त्वमनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सहिता सन्धिः सहसा गणेशविद्या गणकऋषिः निश्चय गायत्री छन्दः गणपतिर्देवता। ओम गङ्गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पापं कुशमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टियादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेध्यते स सर्वविघ्नैर्बाध्यते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसे कृतं पापं नाश्यति प्रातर्धियानो रात्रे कृतं पापं नाश्यति सायं प्रातः प्रायुजानो अपापो भवति सर्वत्राधियानो पापविघ्नो भवति धर्मार्थकाममोक्षं च विन्द्यति। इदम् अथर्वशीर्षं शिष्याय न देयं
यो यदि मोहाद्याशति स पापीयान भवति सहस्रावृतनाथ यम यम कामधीते तं तमेन साध्येत् अनेन गणपतिं भीसिं च यति स वाग्मी भवति चतुर्थयामन प्रसन्न जपति स विद्यावान भवति स यशोवान भवति इत्यर्थवर्णवाक्यं ब्रह्माध्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वाकुर्जयति स वैष्णवोपमो भवति यो लाजर्यति स यशोवान भवति स मेधावान भवति यो मोदक सहस्रेण यजति स वाञ्छितफलं प्राप्नोति यः साजिस्मृतिर्जयति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रति माशं निधो वाजपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्वति य एवं वेद इत्युपनिषत् ओम सहनावतु सहनो भुनक्तु सवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम भद्रं कर्णैभिः शृणुयाम देवा भद्रं पश्येमाशिभिर्यत्राः स्थिरङ्गैस्तुष्टुवासन्तनुभिः वयसेम देवहितं यदायुः ओम स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाशिभिर्यत्राः स्थिरङ्गैस्तुष्टुवासन्तनुभिः वयसेम देवहितं यदायुः ओम स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम तन्मामवतु तद्वक्तारवतु अवतु माम् अवतु वक्तारम् ओम शान्तिः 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 ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं माम् औ वक्तारम् औ श्रोतारम् औ दातारम् औ धातारम् अवानुचानमौ शिष्यम् औ पश्चातात् औ पुरस्तात् औ उत्तरातात् औ दक्षिणातात् औ चोर्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्प्रतिष्ठति सर्वं जगदिदं तत्प्रतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणत्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोऽहं गणादिं पूर्वमुच्चार्य वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सहिता सन्धिः सहसा गणेशविद्या गणकऋषिः निश्चय गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पापं कुशमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टियादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः
नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेध्यते स सर्वविघ्नैर्बाध्यते स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसे कृतं पापं नाश्यति प्रातर्धियानो रात्रे कृतं पापं नाश्यति। सायं प्रातः प्रायुजानो अपापो भवति सर्वत्राधियानो पाप विघ्नो भवति। धर्मार्थ काम मोक्षं च विन्द्यति। इदम् अथर्वशीर्षं शिष्याय न देयम् यो यदि मोहाद्यास्यति स पापी यान भवति। सहस्रावृतनाथ यं यमकामधीते तं तमेन साध्येत्। अनेन गणपतिं भीषिं चयति स वाग्मी भवति। चतुर्थयामन् प्रसन्न जपति स विद्यावान् भवति स यशोवान् भवति। इत्यर्थवर्णवाक्यं ब्रह्माध्यावरणं विद्यात् न बिभेति कदाचनेति। यो दुर्वाकुर्जयति स वैष्णवोपमो भवति। यो लाजर्यति स यशोवान् भवति स मेधावान् भवति। यो मोदक सहस्रेण यजति स वाञ्छितफलं प्राप्नोति। यः साजिस्मृतिर्जयति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रति माशं निधो वाजपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्वति य एवं वेद इत्युपनिषत्। ओम सहनावतु सहनो भुनक्तु सवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम भद्रं कर्णैभिः शृणुयाम देवा भद्रं पश्येमाशिभिर्यत्राः स्थिरङ्गैस्तुष्टुवासन्तनुभिः वयसेम देवहितं यदायुः। ओम स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाशिभिर्यत्राः स्थिरङ्गैस्तुष्टुवासन्तनुभिः वयसेम देवहितं यदायुः। ओम स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम तन्मामवतु तद्वक्तारवतु अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि। औ त्वं माम् औ वक्तारम् औ श्रोतारम् औ दातारम् अवधातारम् अवानुचानमौ शिष्यम् औ पश्चातात् औ पुरस्तात् अवोत्तरातात् औ दक्षिणातात् औ चोर्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितयोषि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोषि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्प्रतिष्ठति सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणत्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोऽहम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्त्वमनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम्
सहिता संधिः सहसा गणेश विद्या गणकृषिः निश्चय गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पापं कुशमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाशसं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टियादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेध्यते स सर्वविघ्नैर्बाध्यते स पञ्चमहापापात् प्रमुच्यते सायं ध्यानो दिवसे कृतं पापं नाश्यति प्रातर्ध्यानो रात्रे कृतं पापं नाश्यति सायं प्रातः प्रायुजानो अपापो भवति सर्वत्राधियानो पापविघ्नो भवति धर्मार्थकाममोक्षं च विन्द्यति। इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहाद्यास्यति स पापी यान भवति सहस्रावृतनाथ यं यमकामधीते तं तमेन साध्येत्। अनेन गणपतिं भीषिं चयति स वाग्मी भवति चतुर्थयामन् प्रसन्न जपति स विद्यावान् भवति स यशोवान् भवति इत्यर्थवर्णवाक्यं ब्रह्माध्यावरणं विद्यात् न बिभेति कदाचनेति। यो दुर्वाकुर्जयति स वैष्णवोपमो भवति यो लाजर्यति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति यः साजिस्मृतिर्जयति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रति माशं निधो वाजपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्वति य एवं वेद इत्युपनिषत्। ॐ सहनावतु सहनो भुनक्तु सवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाशिभिर्यत्राः स्थिरङ्गैस्तुष्टुवासन्तनुभिः वयसेम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाशिभिर्यत्राः स्थिरङ्गैस्तुष्टुवासन्तनुभिः वयसेम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ तन्मामवतु तद्वक्तारवतु अवतु माम् अवतु वक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं माम् औ वक्तारम् औ श्रोतारम् औ दातारम् अवधातारम् अवानुचानमौ शिष्यम् औ पश्चातात् औ पुरस्तात् अवोत्तरातात् औ दक्षिणातात् औ चोर्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितयोषि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोषि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्प्रतिष्ठति सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणत्रयातीतः
त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोऽहम् गणादिं पूर्वमुच्चार्य वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्त्वमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सहिता सन्धिः सहसा गणेशविद्या गणकऋषिः निश्चय गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पापं कुशमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टियादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतत् अथर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेध्यते स सर्वविघ्नैर्बाध्यते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसे कृतं पापं नाश्यति प्रातर्धियानो रात्रे कृतं पापं नाश्यति सायं प्रातः प्रायुजानो अपापो भवति सर्वत्राधियानो पापविघ्नो भवति धर्मार्थकाममोक्षं च विन्द्यति इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहाद्यास्यति स पापी यान भवति सहस्रावृतनाथ यं यमकामधीते तं तमेन साध्येत् अनेन गणपतिं भीषिं चयति स वाग्मी भवति चतुर्थयामन् प्रसन्न जपति स विद्यावान् भवति स यशोवान् भवति इत्यर्थवर्णवाक्यं ब्रह्माध्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वाकुर्जयति स वैष्णवोपमो भवति यो लाजर्यति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति यः साजिस्मृतिर्जयति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रति माशं निधो वाजपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्वति य एवं वेद इत्युपनिषत् ॐ सहनावतु सहनो भुनक्तु सवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाशिभिर्यत्राः स्थिरङ्गैस्तुष्टुवासन्तनुभिः वयसेम देवहितं यदायुः ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 इति श्रीगणपति अथर्वशीर्षं श्रीगणेशार्पणमस्तु। ॐ गं गणपते नमः।